ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हलन्तपुल्लिङ्गप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र एकविंशः पाठः गतपाठः प्रवृत्तः। अस्मिन् एकविंशे पाठे तत्र वयं सर्वादौ तावत् होहन्तेर्ण्यन्येषु इति सूत्रसम्बद्धं विमर्शं कृतवन्तः। नाम तत्सम्बन्धिनी उदाहरणानि दृष्टवन्तः। तत्र वृत्रघ्नः इति बहुवचनस्य उदाहरणं, वृत्रघ्नः इति च तृतीयाविभक्तेः एकवचनस्य उदाहरणम्। एवञ्च क्रमशः सर्वासु विभक्तिषु यानि यानि उदाहरणानि अत्र सम्भवन्ति तानि अस्माभिः निर्मीयमाणानि वर्तन्ते। तत्र होहन्तिर्ण्यन्येषु नाम इत्यनेन सूत्रेण किम् उच्यते, किम् उक्तम् इति चेत् ङितिणिति च प्रत्यये नकारे च परे हन्तेः हकारस्य कुत्वं स्यात् इति। अतः हकारस्य स्थाने घकारः लभ्यते। अतः वृत्रघ्नः इति रूपं तत्र द्वितीयाविभक्तेः बहुवचने सिद्धं भवति। तत्र तदेव णत्वं प्राप्तं भवति। एकाजुत्रपदेणः इति वा कुमति च इति वा तस्य णत्वं न भवतु इति एतदर्थं तत्र योगविभागपूर्वकम् अस्माभिः तत्र सूत्रम् आरब्धं हन्तेरत्पूर्वस्य इति। तत्र आदौ प्रथमं सूत्रं पठितं हन्तेः इति। तस्य सूत्रस्य अर्थः च अस्माभिः दृष्टः यत् उपसर्गस्थात् निमित्तात् परस्य हन्तेर्नस्य णत्वं स्यात् इति। प्रहण्यात् एवं खलु इति रूपं सिद्धं। तदनन्तरं योगविभागद्वारा तत्र नियमः कश्चन विशिष्टः पठितः। तत्र उक्तम् अत्पूर्वस्य हन्तेरत्पूर्वस्य एव नकारस्य णत्वम् इति। यदि अत्पूर्वः हन् धातोः नकारः नास्ति, अत्पूर्वः नाम अकारपूर्वः, ह्रस्वाकारपूर्वः, तर्हि तु णत्वं न भवति। यथा तदेव वृत्रघ्नः इत्यादिषु तत्र अल्लोपो नः इत्यनेन अकारस्य लोपः भवति। अतः कृत्वा एव तत्र यः नकारः हन् धातोः भवति सः अपूर्वः न लभ्यते, अत्पूर्वः न लभ्यते, परन्तु हकारपूर्वः लभ्यते। अतः तस्य णत्वं न भवति। यत्र अत्पूर्वकत्वं वर्तते तस्य एव णत्वं भवति। प्रघ्नन्ति इत्यत्र णत्वं न भवति, यतोहि अत्रापि हन् धातुरेव वर्तते। अतः हन् इत्यस्य नकारात् पूर्वं तत्र हकारः नास्ति, क्षन्तव्यः अकारः नास्ति। एवं खलु। अतः प्रकृते णत्वं न भवति योगविभागसामर्थ्यात्। एवं खलु। तत्र वस्तुतः णत्वनिवारणार्थम् एव योगविभागः उक्तः वर्तते, परन्तु कस्यां दशायां केन प्रकारेण णत्वं यत् प्राप्तं वर्तते तस्य योगविभागद्वारा निवृत्तिः कर्तव्या इत्येतस्मिन् विषये अपि तत्र अस्माभिः गतपाठे चर्चा कृता। तत्र मूले उक्तं योगविभागसामर्थ्यात् अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा इति न्यायं बाधित्वा एकाजुत्रपदेण इति णत्वमपि निवर्तते इति
अस्याः पङ्क्तेः समन्वयनम् अस्माभिः कृतं। नाम अत्र एका परिभाषा पठिता, अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा। अनन्तरस्य नाम समीपस्थस्य एव तत्र विधिः अथवा निषेधः। विधिः अपि लक्ष्यानुरोधेन भवति, निषेधोऽपि लक्ष्यानुरोधेन भवति, परन्तु अनन्तरस्य भवति, नाम समीपस्थस्य एव भवति इति चेत् तत्र उक्तं प्रातिपदिकान्तरं विभक्तिषु एकादुत्तरपदेन कुमति च हन्तेरत्पूर्वस्य इत्येवं रीत्या सूत्रपाठक्रमः भवति। ततश्च अनन्तरस्य विधिः इति न्यायेन अत्पूर्वस्य इति नियमेन, नाम अत्पूर्वस्य इति नियमः यः कृतः, नाम सिद्धे सति आरभ्यमाणः विधिनियमाय भवति अत्पूर्वस्य इति उक्तं, तेन प्रघ्नन्ति इत्यत्र हन्तेः अव्यवहितणत्वम् एव निवर्तते, न तु अन्यत्। नाम अन्यत् नाम अव्यवहितं नाम अत्पूर्वस्य समीपस्थम् अव्यवहितं किं सूत्रं वर्तते इति चेत् हन्तेः इत्येव वर्तते। एवं खलु, नान्यत्, केवलः अयं हन्तेः इत्येव वर्तते। अतः तस्य एव निषेधः कर्तुं शक्यते अत्पूर्वस्य इति विभक्तेन सूत्रेण। परन्तु ततः पूर्वं ये अनन्तरविधयः न वर्तन्ते, अव्यवहिताः विधयः वर्तन्ते, के कुमति च एकाजुत्तरपदेणः अथवा प्रातिपदिकान्तरं विभक्तिषु, तैः विहितन्नत्वं तु एतेन बाधितुं न शक्येत। केन? अत्पूर्वस्य इति विभक्तेन सूत्रेण। अत एव तर्हि तत्र तदेव हन्तेः इत्यस्य तु उपचारः जातः, परन्तु तदेव एकाजुत्तरपदेण इत्यनेनापि तत्र वृत्रघ्नः अथवा वृत्रघ्नः इत्यादिषु अणत्वं प्राप्नोति एव खलु। कुमति च इत्यनेनापि प्राप्नोति, एतत् गतपाठे अस्माभिः श्रुतम्। अतः तस्य अणत्वस्य निवृत्तिः न स्यात्, तदर्थं तत्र उच्यते, अस्माभिः पठितं। नाम योगविभागसामर्थ्यात् वस्तुतः अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा इति न्यायं बाधित्वा एकाजुत्तरपदेण इति णत्वमपि निवर्तते, नाम अव्यवहितम् णत्वमपि निवर्तते। अस्मिन्नेव विषये गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः अस्माभिः इत्थं पठिता। यदि अत्पूर्वस्य इत्यनेन हन्तेः इति णत्वमेव व्यावर्त्येत तर्हि हन्तेरत्पूर्वस्य इति एकमेव सूत्रं स्यात्। उपसर्गस्थात् निमित्तात् परस्य हन्तेरत्पूर्वस्य न णत्वम् इत्यतावता एव प्रघ्नन्ति इत्यत्र णत्वनिवृत्तिसम्भवात्। अतः योगविभागसामर्थ्यात् णत्वमात्रस्य अयं नियमः इति विज्ञायते इत्यर्थः। नाम कीदृशमपि णत्वं वा भवतु, व्यवहितेन विधीयमानम् अव्यवहितेन विधीयमानम्। अव्यवहितं हन्तेः इति सूत्रं, व्यवहितानि तु प्रातिपदिकान्तरं विभक्तिषु एकाजुत्तरपदेन कुमति च इत्यादीनि। एवं खलु। ततः उक्तम् एकाजुत्तरेति इति णत्वमपि निवर्तते। नाम तदेव कुमति च इत्यस्य प्रातिपदिकान्तस्य इत्यस्य चोपलक्षणं, नाम एकाजुत्तरपदेन इत्यनेन प्रातिपदिकान्तस्य नाम विभक्तिषु कुमति च इति एतद्द्वयमपि ग्राह्यम् इति भावः, अथवा गृहीतं भवति इति। अग्रे उक्तम् अलोपस्य पूर्वस्मादपि विधौ स्थानिवत्वात् एकाच्त्वम् उत्तरपदस्य बोध्यं। नाम एकाजुत्तरपदेन इत्यस्य यदि प्रवृत्त्या भाव्यं तर्हि तस्य एकाजुत्तरपदत्वं स्यात्, तच्च स्थानिवद्भावेन लभ्यते एव। तत्पूर्वमपि अस्माभिः उक्तं, नाम पठितमासीत् गतपाठस्य आरम्भे इति। एतावान् विषयेशः अस्माभिः गते पाठे उक्तः। अधुना तावत् अत्र विस्तरेण एतदर्थमुक्तम् यत् अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा भवति इति एषः न्यायः सुष्ठुतया अस्माभिः अत्रैव अवगन्तव्यः वर्तते। अपि च अनन्तरविधयः, नाम यस्य विधिः वा प्रतिषेधो वा उच्यमानः वर्तते,
सः तस्मात् सूत्रात् परतः अपि भवितुमर्हति, पूर्वतः अपि भवितुमर्हति। यथा अत्र पश्यन्तु, अत्र पूर्वतः वर्तते। अत्पूर्वस्य इत्यस्य समीपस्थः विधिः हन्तेः इति, नाम योगविभागानन्तरं यः लब्धः वर्तते। अव्यवहितः विधिः, व्यवहितास्तु अन्ये सन्ति एव, कुमति च, एकाजुत्तरपदेणः, प्रातिपदिकान्तरं विभक्तिषु च, एवम् अग्रे अपि भवितुमर्हन्ति। परन्तु प्राप्तिः केषां प्रथमतया उपस्थितिः कस्य केषां जायमाना वर्तते, कस्य सूत्रस्य जायमाना वर्तते। तत् सूत्रम् अस्माभिः द्रष्टव्यं भवति। तत् सूत्रमादाय अनन्तरस्य विधिर्वा भवति, प्रतिषेधो वा भवति इति अस्माभिः वक्तव्यं भवति इति भावः। समीचीनम्। अत्रैव मया किञ्चित् भवतां सौकर्यार्थं गतपाठे नागेशस्य परिभाषेन्दुशेखरे यः पक्षः उपस्थापितः, तत्र वाछन्दसि सेर्ष्य पिच्च इति सूत्रद्वयमादाय भवन्तः अधिकस्पष्टताम् इच्छन्ति, इतोपि अगाधतया एतां परिभाषां विविधैः उदाहरणैः, विविधैः पक्षैः अवगन्तुम् इच्छन्ति, तर्हि परिभाषेन्दुशेखरः इति ग्रन्थोऽपि द्रष्टुं शक्यः। परन्तु अधुना अत्रत्यः विषयः अवगतश्चेत् तत्रत्यः विषयः अवगतः इत्येव अहं चिन्तयामि। यतोहि तत्रापेक्षया अत्र सारल्यम् अस्ति, परन्तु चिन्तनं गभीरम् अपेक्षितम् अत्रापि। अर्थात् गभीरं नाम अस्य विचारस्य शृङ्खलायाः मध्यभागात् एकोऽपि बन्धः तत्र भग्नः, त्रुटितः यथा च न स्यात्, तथा क्रमशः सर्वान् विषयान् बुद्धौ स्थापयन्तः पश्यामः चेत् अवगमनं नूनमेव भवति इति एतावान् भागः अस्माभिः गते पाठे पठितः। अयं च एकविंशः पाठः हलन्तपुल्लिङ्गप्रकरणस्य प्रवृत्तः। अधुना तावत् हलन्तपुल्लिङ्गप्रकरणस्यास्य द्वाविंशः पाठः अस्माकं क्रमे अग्रे भवति तत्र आरब्धः। तस्मिन्नेव क्रमे व्याख्यात्रा पुनः कश्चन पूर्वपक्षः उपस्थाप्यमानः वर्तते, पश्यामः। कथयति, न च पूर्वत्र सिद्धेन स्थानिवत् इति वाच्यं। नाम एतद् तत्र अयं विचारः प्रचलति, यत्र एकाजुत्तरपदेणः इत्यनेन अणत्वस्य प्राप्तेः प्रसङ्गः अस्माभिः चिन्त्यते। नाम स्थानिवद्भावेन अत्र अकारः लभ्यते इति कृत्वा हन् इत्यस्य यः अकारः लुप्तः भवति, लोपो नः इत्यनेन। कथयति, न च पूर्वत्र सिद्धे न स्थानिवत् इति वाच्यमिति पूर्वं पठितं खलु अस्माभिः वचनं। कुतः कथयति, तस्य दोषः संयोगादिलोपलत्वणत्वेषु इत्युक्तेः। नाम पूर्वत्र सिद्धेन स्थानिवत् इति यद् वचनं वर्तते, तद्वचनम् एषु विधिषु न प्रवर्तते। तदिदम् अस्माभिः अजन्ताधिकारे पठितमासीत्, भवन्तः स्मरेयुः। अणत्वेषु पश्यन्तु, तस्य दोषः संयोगादिलोपलत्वणत्वेषु, नाम तेषु विधिषु णत्वमपि परिगणितं वर्तते। अतः तत्र पूर्वत्र सिद्धेन स्थानिवत् इति न प्रवर्तते इति भावः। एवं किल, अणत्वञ्च पूर्वत्र सिद्धिं तत्र भवति, अथवा पूर्वत्र सिद्धियो विषयः भवति, अर्थात् असिद्धकाण्डस्थः विषयः अयं भवति। अग्रे पुनः अत्र कश्चन विचारः उपस्थाप्यते। ननु वृत्रघ्न इत्यत्र हो हन्तेर्नन्येषु इति कथं कुत्वम्? वृत्रघ्नः इति रूपं साधितं खलु अस्माभिः द्वितीयाविभक्तेः बहुवचने। इति णिति च परे नकारे च परे हन्तेः हकारस्य कुत्वं स्यात् इति खलु उक्तं। तत्र आक्षिप्यमानं वर्तते। नाम कुत्वानन्तरं वयं हकारस्य स्थाने घकारं प्राप्नुमः खलु। अतः तत्रैव उच्यमानं वर्तते, किं पश्यन्तु, इति कथं कुत्वं, नाम कुत्वं कथं, कुतः पृच्छ्यते चेत् कथयति,
पूर्वस्य विधौ अल्लोपस्य स्थानिवत्वात् इत्यत आह। एवं खलु पूर्वस्य विधौ अल्लोपस्य स्थानिवत्वात् नाम अल्लोपः यः कृतः अत्र केन अल्लोपो नः इत्यनेन वा न वा सः अचः परस्मिन् पूर्वविधौ इत्यनेन स्थानिवद्भावेन लभ्यते एव खलु। स्थानिवद्भावश्च भवत्येव इत्यपि उक्तमेव अधुनैव, अतः एव तत्र एकाजुत्रपदत्वम् इति सम्भवति इति। तर्हि स्थानिवद्भावेन अकारव्यवधानं यदि जातं तर्हि नकारपरकत्वाभावात् नाम हकारात् परतः नकारः न लभ्यते, यः होहन्ते ऋणिन्येषु इत्यस्मै सूत्राय अपेक्षितः भवति वा न वा। एवं किल। तर्हि कथ्यते नकारपरकत्वाभावात् न किं कथयति कथं कृतं पूर्वलोपस्य पूर्वस्य विधौ अल्लोपस्य पूर्वः विधिः कः अत्र अचः परस्मिन् पूर्वविधौ इति सूत्रानुसारं हकारस्य कुत्वम् अल्लोपस्य स्थानिवत्वात् नाम अल्लोपः स्थानिवद्भावं प्राप्नोति। स्थानिवद्भावं प्राप्नोति चेत् अकारेण व्यवधानं तत्र भवति, नकारपरकत्वं न लभ्यते। नकारपरकत्वम् अपेक्षितं भवति होहन्ते णिन्येषु इत्यस्मै सूत्राय वा न वा इत्यत आह। अतः कथयति किं कथयति नकारे परे इति नाम समाधानं कथयति, समस्यायाः उत्पादनं कृत्वा ततः समाधानम् इदानीं बोधयन्नस्ति अस्माकं कृते। नकारे परे इति यद्यपि पूर्वपक्षः मूले न स्थापितः, मूलपङ्क्तिं दृष्ट्वा तत्र पूर्वपक्षः अस्माभिः उद्भावनीयः भवति, किमर्थम् एषा पङ्क्तिः उक्ता, ततः विषयः सः स्पष्टतां गच्छति। नकारे परे इति मूले पश्यन्तु, नकारे परे कुत्वविधिसामर्थ्यात् अल्लोपो न स्थानिवत् इति। एवं खलु नाम नकारः परतः यदा भवति तदा कुत्वविधिसामर्थ्यात् केन होहन्ते णिन्येषु इत्यनेन खलु कुत्वं क्रियते। यदि अकारेण व्यवधानं जातं तत्र नकारपरकत्वमेव न लभ्यते तर्हि तु कुत्वविधानं व्यर्थं, हन्धातोः कुत्वस्य विधानमेव व्यर्थं नकारे परतः। व्यर्थं चेत् तर्हि तस्य प्रयोजनं न भवति, ऋषिः आक्षिप्तः भवति इति चेत् तत्र उच्यते नाम कुत्वविधिसामर्थ्याद् अल्लोपो न स्थानिवत् नाम कुत्वविधानसामर्थ्यादेव होहन्ते णिन्येषु इत्यनेन नकारे परतः हन्धातोः हकारस्य कुत्वं विहितं तद्विधानसामर्थ्यादेव न स्थानिवत् नाम अल्लोपः न स्थानिवत् नाम अकारः यः अत्र लुप्तः वर्तते सः स्थानिवद्भावं न प्राप्नोति, परन्तु कुत्वविधौ एव इति अपि स्मर्तव्यम्। एवं खलु कुत्वविधावेव। एवं किल। यतोहि पूर्वमस्माभिः एकाजुत्तरपदेन इत्यनेन णत्वस्य प्राप्तिः खलु तत्र दर्श्यमाना आसीत्। तत् कदा सम्भवति यदा अकारः तत्र स्थानिवद्भावेन लभ्यते। ततः एव योगविभागस्य चारितार्थ्यमपि अस्माभिः तत्र प्रतिपादितं नाम व्यवहितस्य अव्यवहितस्य सर्वविधस्यापि णत्वस्य निवारणार्थं तत्र अर्थात् अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा भवति इत्यस्य निवारणार्थम् अत्र योगविभागः अपेक्षितः इत्यपि अस्माभिः अनुपदमेव उक्तम्। अतः अत्र इदमेव तत्र समाधीयते नाम समाधानं वर्तते नकारे परे कुत्वविधिसामर्थ्याद् अल्लोपो न स्थानिवत् नाम नकारः यदा परतः भवति तदा कुत्वविधिसामर्थ्यादेव अल्लोपः अकारस्य लोपः यः भवति सः स्थानिवद्भावं न प्राप्नोति कुत्वविधौ। णत्वविधौ तु प्राप्नोति परन्तु तस्य णत्वस्य निवारणं योगविभागसामर्थ्यात् क्रियते। एवं खलु। अतः वृत्रघ्नः इति रूपं सिद्धं भवति। सम्यक्।
ततः तृतीयाविभक्तेः एकवचनस्य रूपं दत्तमस्ति मूले वृत्रघ्ना इति। एवं खलु। तत्रापि प्रक्रिया समाना एव। लोपो नः इत्यनेन अकारस्य लोपः भवति, कुत्वं भवति। योगविभागसामर्थ्यात् णत्वं निवृत्तं भवति, णत्वं न भवति, वृत्रघ्ना इत्येव रूपं तत्र भवति इति। सम्यक्। तत्र इत्यादि आदिशब्देन अन्येपि अत्र प्रयोगाः अवगन्तव्याः। तदेव वृत्रघ्नः वृत्रहभ्यां वृत्रहभिः। एवं खलु। चतुर्थी वृत्रघ्ने वृत्रहभ्यां वृत्रहभ्यः। पञ्चमी वृत्रघ्नः वृत्रहभ्यां वृत्रहभ्यः। षष्ठी वृत्रघ्नः वृत्रघ्नोः वृत्रघ्नां। सप्तमी विभाषाङीष्योः इति भविष्यति। वृत्रहणि वृत्रघ्नि वृत्रघ्नोः वृत्रहसु। हे वृत्रहन् हे वृत्रहणो हे वृत्रहणः। गतपाठे प्रायः इमानि रूपाणि उक्तानि वा मया न स्मरामि, अतः पुनः अपि उक्तानि। अस्तु, भवतु न। तर्हि अग्रे कथयति। माधवमतं दूषयितुम् अनुवदति। कश्चन माधवाचार्यः, तस्य मतम् अत्र किञ्चिन भवति, तस्य मतस्य सामीचीन्यं नास्ति, अतः तस्य दूषणं कर्तुम् अथवा तस्य मतं दूषयितुम् अनुवदति, नाम कथयति। यस्त्विति मूले पश्यन्तु। यस्तु वृत्रघ्नः इत्यादौ वैकल्पिकं णत्वं माधवेन उक्तम्। वृत्रघ्नः इत्यत्र एव विकल्पेन णत्वं भवति इत्युच्यताम्। तत्र आदौ कथयति व्याख्याता। यस्त्विति तुः पूर्ववैषम्ये। तुः इति पूर्ववैषम्यार्थे प्रयुज्यते। एवं खलु। न तेन सह अस्माकं विचारवैषम्यं वर्तते। तेन यदुक्तं तत् सम्यक् नास्ति इति। तस्य दूषणाय इदानीं वाक्यम् आरभ्यते इति भावः। तेन तस्य विचारेण सह अस्माकं वैषम्यं वर्तते, तेन सम्यक् सिद्धान्तः न प्रतिपाद्यमानः वर्तते इति भावः। अग्रे कथयति। वैकल्पिकमिति नाम तत्र माधवाचार्यस्य मतेन वृत्रघ्नः इत्यपि भवति, वृत्रघ्नः इत्यपि भवति। णत्वस्य विकल्पं सः उक्तवान् अस्ति। प्रातिपदिकान्त इति विहितमित्यर्थः। नाम प्रातिपदिकान्तनून् विभक्तिषु इत्यनेन सूत्रेण तत् कथयति, नाम विकल्पेन भवति। तद्भाष्यवार्तिकविरुद्धम् इत्युच्यते। नाम भाष्ये तथा स्वारस्यं यत्किमपि नास्ति, वार्तिककृतापि तथा किमपि प्रतिपादनं न कृतं वर्तते। तद्भाष्यवार्तिकविरुद्धं भवति इति। एवं खलु। कथयति। नाम तत्र भाष्यं किं वर्तते, कथं वर्तते, तत्रत्यं भाष्यमेव आनीय अत्र उपस्थापयन् अस्ति। भवन्तः अपि पश्यन्तु यत् तत्र कः विचारः आगतः अस्ति। अध्येतारः स्वयमेव तत्र पश्येयुः। तेन कथं ज्ञातं भवति यत् तत्र माधवाचार्यस्य वैकल्पिकस्य णत्वस्य वैकल्पिकविधानं यद् वर्तते वृत्रघ्न इत्यादिषु, नाम यदि माधवाचार्येण यत् प्रतिपाद्यते तन्न युज्यते, तत्र भाष्यस्य विरोधः भवति। अतः स्वयमेव भवन्तः ताः पङ्क्तिः पठन्तु इति कृत्वा व्याख्यात्र अत्र उच्यमानं वर्तते। भाष्यस्य पङ्क्तिः इत्थं कथयति। अग्रे किं कथयति चेत् कुव्यवायेहादेशेषु प्रतिषेधो वक्तव्यः इति भाष्ये उक्तं। नाम कुव्यवाये नाम तेन व्यवायः यदा भवति, व्यवधानं यदा भवति घकारव्यवधाने सति, आदेशेषु प्रतिषेधो वक्तव्यः।
हकारस्य स्थाने ये आदेशाः वर्तन्ते तेषु सत्सु प्रतिषेधः वक्तव्यः, निषेधो वक्तव्यः। किं प्रयोजनं वृत्रघ्नः, सृग्नः, प्राघानि, इमानि उदाहरणानि प्रयोजनानि भवन्ति। अग्रे कथयति हन्तेरत्पूर्वस्य इति सूत्रे अत्पूर्वग्रहणं न कर्तव्यम् इति तत्र उक्तम्। इति अट्कुप्वाङ्नुम् इति सूत्रे भाष्यं। तत्र अट्कुवाङ्नुम् इति सूत्रे भाष्ये उक्तं। कथयति अत्र णत्वे प्रकरणे हादेशकुव्यवाये प्रतिषेधविज्ञानात्। अणत्वप्रकरणे हादेशस्य हा स्थाने यः लोपादेशः हौहन्तेः ङिनिष् यः जातः वर्तते तस्य कुव्यवाये नाम कवर्गेण व्यवधाने सति प्रतिषेधविज्ञानात् भाष्ये प्रतिषेधः दृश्यते। प्रातिपदिकान्तनुं विभक्तिषु इति णत्वमपि हादेशकुव्यवाये न भवति इति विज्ञायते। प्रातिपदिकान्तनुं विभक्तिषु इत्यनेन यत् प्राप्यमाणं णत्वं भवति तद् हकारस्य यः आदेशः कुत्वः आदेशभूतं कुत्वं यद् वर्तते तस्य व्यवाये अपि न भवति, नाम व्यवधाने सत्यपि न भवति, एवं विज्ञायते। कथयति तद्विरोधात् माधवमतम् उपेक्ष्यम् इत्यर्थः। अतः माधवेन अत्र योगविभागात् किमपि कल्पयित्वा विकल्पः यः साधितः वर्तते सः उपेक्ष्यः भाष्यविरुद्धं तेन यत्तं वर्तते इति भावः। एवं खलु? तदेव तत्र मूले उक्तं यत् वृत्रघ्नः इत्यादौ वैकल्पिकं नत्वं माधवेन उक्तं तद्भाष्ये विरुद्धम् इति। भाष्ये तथा यत्किमपि न उक्तं वर्तते। भाष्यं दृष्ट्वा इत्थमेव ज्ञायते प्रकृते कथमपि णत्वं न भविष्यति कुव्यवाये सत्यपि हन्धातोः विषये। अग्रे कथयति एवमिति। तत्र मूले उक्तं खलु एवं। पश्यन्तु मूले एवं शारङ्गिन् यशस्विन् अर्यमन् पूषन् एवं खलु इन्हन् पूषार्यमणां शौ इति खलु अस्माभिः आरब्धमिदं। तत्र हन्धातोः सूत्रमादाय हन्धातोः प्रसङ्गमादाय एतावता सर्वेपि विमर्शाः कृताः। तत्र अन्येपि विषयाः सन्ति खलु इन् अस्ति, पूषन् अस्ति, अर्यमन् अस्ति, तान् अपि अत्र कथयन् अस्ति। आदौ इन्नन्तान् कथयन् अस्ति। इन्नन्तद्वयम् अस्ति तत्र किं शारङ्गिन् यशस्विन् वा न वा इति इन्नन्तस्य उदाहरणद्वयं स्वीकृतं। तर्हि इन्हन् पूषार्यमणां शौ इत्यत्र अन्या कः अर्यमन् पूषन् इति च वर्तते। पूषन् वस्तुतः अर्यमन् इत्यतः पूर्वं वर्तते। नाम किमर्थं मया इन्हन् पूषार्यमणां शौ इति उक्तं वस्तुतः सौ च इत्यत्रापि तस्य एव अनुवर्तनम् अस्ति खलु। अत एव सौ च इत्यस्य कः अर्थः कृतः इन्नादीनाम् उपधायाः दीर्घः स्यात् असम्बुद्धौ सौपरे इति। एवं खलु। अतः तान् शब्दान् अपि अत्र स्मरन् अस्ति, तेषां रूपसिद्धिविषये अपि कथयन् अस्ति इति भावः। यद्यपि वयं तु अस्माकं क्रमे नकारान्तान् शब्दान् पठन्तः स्मः, परन्तु एते तत्र प्रसङ्गानुरोधेन हन्धातोः विषये आदौ चर्चा कृता, परन्तु अस्मिन् सूत्रे अन्येपि ये सन्ति शब्दाः तेपि नकारान्ताः एव भवन्ति इति कृत्वा तेषां विषये अपि अत्र उच्यमानं वर्तते इति भावः। एवं खलु। तत्र कथयति एवम् इति नाम वृत्रहन् शब्दवद् इत्यर्थः। नाम वृत्रहन् इति शब्दे व्याख्याता कथयन् अस्ति वृत्रहन् इति शब्दे यथा अस्माभिः व्यवस्था ज्ञाता तद्वत् अत्रापि इति भावः।
ततः कथयति इन्हन् पूषारिमणां सौ च इति दीर्घनियममात्रे दृष्टान्तः न तु कुत्वादौ असम्भवात् इति। एवं खलु? एवमेव प्रकृते अपि इमानि रूपाणि भवन्ति, नाम इन्हन् पूषारिमणां सौ इति। कुत्वादौ सः विषयः नास्ति। कुतः? असम्भवात्। तत्र तादृशविषयः एव न चर्च्यते। यथा एतावता तत्र कुत्वं यद् अस्माभिः चर्चितं तत्तु होहन्तेर्यणन्येषु इति सूत्रम् आदाय अस्माभिः चर्चितं किल? एवं किल? ततः एव कुमति च इत्यादि विषयाः अणत्वविषयश्चापि तत्र चर्चितः। अतः इन्हन् पूषारिमणां सौ च इति दीर्घनियममात्रे दृष्टान्तः भवति। नाम यथा तत्र वृत्रहन् इत्यत्र दीर्घः कृतः सौ च इत्यनेन, तद्वत् एतेषु शब्देषु अपि भवति शारङ्गिन्, यशस्विन्, आर्यमन्, पूषन्। तद्वद् भवन्तः कुत्वं नाम कुत्वमपि अत्र तद्वदेव भवति इति न चिन्तनीयं। कुतः? तस्य तु सम्बन्धः नास्ति। अत्र हन् धातुः नास्ति येषु शब्देषु। शारङ्गिन् अत्र हन् नास्ति, यशस्विन् अत्र हन् नास्ति, आर्यमन् इत्यत्र हन् नास्ति, पूषन् इत्यत्रापि हन् नास्ति। एवं किल? अतः होहन्तेर्यणन्येषु इत्यनेन कुत्वस्य असम्भवः अत्र वर्तते इति एकैकं कथयति। पश्यन्तु किं कथयति। शारङ्गम् अस्य अस्ति इति अस्य अस्ति इत्यर्थे अत इनिठनौ इति मत्वर्थीयः इनिः। एवं खलु? तत्र शारङ्ग इति शब्दात् इनि प्रत्ययः भवति, तद्धितप्रत्ययः। कस्मिन् अर्थे? अस्य अस्ति इत्यस्मिन् अर्थे। अतः शारङ्ग इनि इत्यस्य इन् इति अवशिष्यते। शारङ्ग इन्। यस्य चैत्यनेन अकारलोपः भवति। शारङ्ग इन्, शारङ्गिन् इति मूलशब्दः सिद्धः भवति। एवं खलु? ततः यशस्विन् नाम इन्नन्तस्य उच्यमानं वर्तते। अतः अग्रे यशस्विन् इति विषये कथयन्नस्ति, परन्तु ततः पूर्वं तदेव शारङ्गिन् इत्यस्य रूपाणि कथं भवेयुः इति चेत् शारङ्गी, शारङ्गिणौ, शारङ्गिणः, णत्वं तु अत्रापि वर्तते। ततः शारङ्गिणं, शारङ्गिणौ, शारङ्गिणः इति द्वितीया। परन्तु सम्बोधने कथं? हे शारङ्गिन्, हे शारङ्गिणौ, हे शारङ्गिणः। तृतीया शारङ्गिणौ, द्वितीया शारङ्गिणं, शारङ्गिणौ, शारङ्गिणः। तृतीया शारङ्गिणा, शारङ्गिभ्यां, शारङ्गिभ्यः। चतुर्थी शारङ्गिणे, शारङ्गिभ्यां, शारङ्गिभ्यः। पञ्चमी शारङ्गिणः, शारङ्गिभ्यां, शारङ्गिभ्यः। षष्ठी शारङ्गिणः, शारङ्गिणोः, शारङ्गिणाम्। सप्तमी शारङ्गिणि, शारङ्गिणोः, शारङ्गिषु। एवं रीत्या अत्र रूपाणि ज्ञेयानि। एवमेव यशस्विन् इत्यस्य विषये कथयति। इन्नन्तस्य अपरम् उदाहरणं यद् भवितुमर्हति तद्विषये कथयति। यशः अस्य अस्ति इत्यर्थे अस्मायामेधः स्रजो विनिः इति विनिः। तद्धितेषु एव इदं पठिष्यते अस्माभिः। किम्? अस्मायामेधः स्रजो विनिः। अतः तत्र यशस् विनिः, विनिः इत्यस्य विन् इति अवशिष्यते। यशस् विन्, यशस्विन्। तस्य यशस्विनौ, यशस्विनः, यशस्विन्
यशस्वी यशस्विनौ यशस्विनः तदेव शौच इत्यनेन उपधादीर्घः भवति। अग्रे कथयति तसौ मत्वर्थे इति भत्वान् नरुत्वं नाम यशस्विन् इत्यवस्थायां मत्वर्थे परतः तसौ तकारान्तं सकारान्तं च भसंज्ञकं न भवति, नैव भसंज्ञकं भवति, एवं खलु। अतः यचिभम् इत्येकमेव भसंज्ञाविधायकं सूत्रमिति न, ततः अग्रेपि वर्तते किं तसौ मत्वर्थे इति भत्वान् न ऋत्वं, नाम तेन भत्वं भवति, भत्वकारणात् ऋत्वमपि तत्र न भवति इति। अतः तत्र नाम यशस्विन् इत्यत्र सकारः तथैव तिष्ठति इति भावः। आं तर्हि सम्बोधने प्रथमा यशस्वी यशस्विनौ यशस्विनः, सम्बोधने हे यशस्विन् हे यशस्विनौ हे यशस्विनः, द्वितीया यशस्विनं यशस्विनौ यशस्विनः, तृतीया यशस्विना यशस्विभ्यां यशस्विभ्यः, चतुर्थी यशस्विने यशस्विभ्यां यशस्विभ्यः, पंचमी यशस्विनः यशस्विभ्यां यशस्विभ्यः, षष्ठी यशस्विनः यशस्विनोः यशस्विनां, सप्तमी यशस्विनी यशस्विनोः यशस्विषु इत्येवं रूपाणि। एवमेव इन्नन्तानां प्रायशः इत्थमेव अन्येषामपि रूपाणि भवन्ति। सत्सु निमित्तेषु तत्र तत्र णत्वम् अवधेयं तावदेव पुल्लिङ्गे। सम्यक्। अग्रे अत्र कश्चन विचारः वर्तते, काचित् विशिष्टा परिभाषा च अत्र पठनीया वर्तते। तत्र व्याख्याता आरभते, पश्यन्तु। नन्वर्थवत् परिभाषया इन्हन् इत्यत्र अर्थवतः एव इनो ग्रहणम्, एषापि परिभाषा अतीव यत्नेन अवगन्तव्या, यतोहि अग्रे अग्रे अस्माकम् अग्रिमप्रकरणेषु असकृत् अस्य न्यायस्य अथवा अस्याः परिभाषायाः आलम्बनमादाय बहूनि कार्याणि साधयिष्यन्ते। कथयति ननु अर्थवतपरिभाषया इन्हन् पूषार्यमणांशौ इति सूत्रमुक्तं खलु, तत्र इन्हन् इत्यादिकमुच्यते, नाम इन् विषये। इत्यत्र अर्थवतः एव इनो ग्रहणं, नाम अर्थवतः एव इनः ग्रहणं भवति। यथा शारङ्ग इत्यस्मात् शब्दात् इनि प्रत्ययः गृहीतः, तस्य इन् इति अवशिष्यते, सः मत्वर्थे विहितः। तस्य इन् इत्यस्य तु अर्थः वर्तते, मत्वर्थकत्वं तस्य वर्तते, यतोहि प्रत्ययः एव इन् रूपः वर्तते। परन्तु तदेव कथयति ततश्च विन् प्रत्यये इनः अनर्थकत्वात्, अर्थात् विन् प्रत्ययः अर्थात् विनि प्रत्ययः, केन अस्माया मेधः सृजो विनिः, तद्धितेषु च यत् सूत्रं पठिष्यते मत्वर्थप्रकरणे तेन, एवं खलु। तस्य किम् अवशिष्यते, विन् इति अवशिष्यते। तस्य विनः एकदेशः यः इन् इति अस्ति सः अनर्थकः, वकारसहितः इन् विन् इति तत्र अर्थवत्वं भजते। सम्यक्। अर्थवदग्रहणे नानर्थकस्य ग्रहणम् इति वयं प्रादुहोडोढ्येशेषेषु इत्यतः आरभ्य शृण्वन्तः स्मः। एवं किल। तर्हि प्रकृते अस्तु, यत्र इन् अस्ति, नाम केवलः इन्नेव वर्तते, यथा इनि प्रत्ययः, तत्र इकारः उच्चारणार्थकः इन्नेव अवशिष्यते, मतुवर्थे विहितः, अत इनिठनौ, तस्य तु अर्थवत्वम् अस्ति, क्लेशो नास्ति। तत्रापि यदि इकारः एव स्यात् अनर्थकः, नकारः एव स्यात् अनर्थकः,
इन् इत्यस्य समग्रस्य कश्चन अर्थो भवति। प्रकृते विन् इति अर्थवान् वर्तते, तस्य एकदेशः इन् वा व वा न वा वि वा, एते तु अनर्थकाः सन्ति। तद्वत् यदन्तस्य दीर्घः शौच इत्यनेन उच्यमानः वर्तते, कस्य? इन्नन्तस्य। न अन्येषामपि उच्यमानः वर्तते, परन्तु अस्माभिः इन्नन्तविषये चर्चा क्रियमाणा वर्तते। सः अर्थवदग्रहणेनानर्थकस्य इति न्यायस्य उपस्थित्या तत्तच्छब्दे सार्थकः एव भवेत्, अर्थसहितः एव भवेत्, निरर्थकः न भवेत्। अर्थात् अर्थवतः एव ग्रहणं करिष्यते। तर्हि शारङ्गिन् इत्यादिषु तु अर्थवत्वमेव अस्ति तस्य। कुतः? यतः सः इन् एव तत्र विहितो भवति। प्रकृते तु तथा नास्ति, प्रकृते तु विन् विहितः वर्तते यशस् शब्दात्। विन् सार्थकः वर्तते, विनः एकदेशः इन् इति निरर्थकः वर्तते। वा न वा? विनः एकदेशः इन् इति तु सुतरां निरर्थकः एव। समीचीनं, तदेव कथयति। ततश्च विन् प्रत्यये इनो अनर्थकत्वात् तस्य कथं ग्रहणं? तर्हि ग्रहणं नाम तर्हि यशस्वी इति रूपं भवद्भिः प्रथमाविभक्तेः एकवचने साधितं खलु, वा न वा? तर्हि प्रथमाविभक्तेः एकवचने तत्र उपधादीर्घः केन? शौच इत्यनेन। शौच इत्यनेन तु इन्नन्तस्य खलु उपधादीर्घः उक्तः, न तु विन्नन्तस्य। कुतः? अर्थवदग्रहणेन अनर्थकस्य इति परिभाषया, वा न वा? विन् इत्यत्र विद्यमानः इन् तु अनर्थकः, शारङ्गिन् इत्यादिषु तु सार्थकः, यतः स एव विहितः तत्र। इत्याशङ्क्य परिहरति, नाम तस्य परिहारं करोति। मूले पश्यन्तु, इङ्गितं करोति व्याख्याता, यशस्विन् इत्यादिना। मूले पश्यन्तु, यशस्विन् इति विन् प्रत्यये इनः अनर्थकत्वे अपि इन्हन् इत्यत्र ग्रहणं भवत्येव। नाम इन्हन् पूषार्यमणां शौ, तदेव खलु अनुवृत्तं शौच इत्यत्र। किञ्च प्रथमाविभक्तेः एकवचने शौच, द्विवचने बहुवचने इत्यादिषु तु तत्र सः नियमः प्रवर्तते एव। नाम इन्हन् पूषार्यमणां शौ, नाम शौ एव, न तु अन्यत्र। अतः द्विवचने बहुवचने दीर्घो न भवति, शौ परतस्तु भवति। सम्यक्, तस्यैव अनुवर्तनं तत्र भवति, तदेव कथयति। तर्हि किमुक्तवान्? मूले इन्हन् इत्यत्र णत्वं भवत्येव, क्षन्तव्यम्, इन्हन् इत्यत्र ग्रहणं भवत्येव। नाम इन्हन् इति यत् शौच इत्यत्र अनुवृत्तं तत्र ग्रहणं विन् प्रत्यये विद्यमानस्य इनः अनर्थकत्वे सत्यपि भवत्येव। नाम इन्नन्तं तत्र स्वीकर्तव्यमेव इति। एवं किल? कुतः? कथमेवम् उच्यते? अर्थवदग्रहणेन अनर्थकस्य ग्रहणमिति कुतः? तर्हि तस्य न्यायस्य का गतिः इति चेत् सः न्यायः सत्क्रियते, तत्र आदरः वर्तते। यतः तेन प्रौढः इत्यादिषु नियमनं क्रियते। अन्यथा प्रौढवान् इत्यत्रापि वृद्धिः भवति स्म, प्रादुः तच्च सूत्रकारेण ज्ञापितमेव वर्तते इदं वचनम्। अर्थवदग्रहणेन अनर्थकस्य ग्रहणं तदेव। भ्रश्च सृज्मृजराजभ्राजच्छांशः इत्यत्र भ्राजेः पृथक् राजग्रहणात् ज्ञापकात् इति तत्र पठितं। तस्य सत्यम् आदरः वर्तते, परन्तु सर्वत्र तन्नापेक्षितम्। अर्थवदग्रहणेन अनर्थकस्य इति सर्वत्र न प्रवर्तते। क्व न प्रवर्तते? तद् अनया परिभाषया उच्यते। परिभाषा अस्ति, अग्रे पश्यन्तु।
अनिनस्मन् ग्रहणान्यर्थवता च अनर्थकेन च तदन्तविधिं प्रयोजयन्ति इति। परिभाषा सम्यक् अवगन्तव्या। पदच्छेदमादौ पश्यन्तु। अनिनस्मन् ग्रहणानि, अनिनस्मन् ग्रहणानि यानि सन्ति तानि अर्थवता च अनर्थकेन च तदन्तविधिं प्रयोजयन्ति। तर्हि अनिनस्मन् ग्रहणानि इति प्रथमान्तं भवति, प्रथमाविभक्तेः बहुवचनान्तं भवति। अर्थवता इति तृतीयान्तं भवति, च इति अव्ययं भवति, अनर्थकेन इति तृतीयान्तं भवति, पुनः च इति अव्ययं भवति, तदन्तविधिम् इति द्वितीयान्तं भवति, प्रयोजयन्ति इति प्रउपसर्गपूर्वकयुजधातोः अण्यन्तः प्रयोगः, अणिजन्तः प्रयोगः भवति। समीचीनम्। तर्हि कोऽर्थः? अर्थात् तत्र आदौ विग्रहः द्रष्टव्यः, ततः अत्र अर्थः स्फुटः भविष्यति। अञ्च इञ्च अस्च मञ्च चत्वारः वर्तन्ते, पश्यन्तु। अन् इन् अस्मन्, अनिनस्मन् ग्रहणानि, अनि अञ्च इञ्च अस्च मञ्च, अनिनस्मनः इतरेतरयोगद्वन्द्वः, अनिनस्मनां ग्रहणं येषु तानि अनिनस्मन् ग्रहणानि, कानि? सूत्राणि इति भावः। तानि अनिनस्मन् ग्रहणानि सूत्राणि। अर्थवता, अर्थः अस्य अस्ति इति अर्थवान्, अर्थवता च अनर्थकेन च तदन्तविधिं प्रयोजयन्ति। नाम अर्थवता नाम एतेषु कश्चन तत्र अर्थवान् अस्ति। केषु? अन् इन् अस्मन्, अथवा अनर्थकः वर्तते अन् इन् अस्मन्, एतेषु एव कोऽपि यदि अनर्थकः अस्ति तथापि तदन्तविधिं प्रयोजयन्ति। नाम यस्य अन्ते एते सार्थकत्वेन वर्तन्ते, निरर्थकत्वेन वा वर्तन्ते, तस्मात् अथवा तदन्तात् क्रियमाणं विधिं प्रवर्तयन्ति इति भावः। यथा प्रकृते शारङ्गिन् इत्यत्र तु इन् इति अर्थवान् वर्तते, यशस्विन् इत्यत्र अनर्थकः वर्तते। अतः अर्थवत्वे सत्यपि अनर्थकत्वे सत्यपि उभयथापि यदि अन्ते एते सन्ति, कथञ्चित् वा सन्ति कस्यचित् प्रातिपदिकस्य अन्ते, तर्हि तदन्तात् प्रातिपदिकात् तत्र क्रियमाणं कार्यं प्रापयन्ति। प्रकृते तु शौच इत्यनेन उपधादीर्घः वर्तते, स च इन्नन्तस्यापि भवति विन्नन्तस्यापि भवति इति भावः। समीचीनम्। प्रकृते क्रमशः उदाहरणानां विषये अपि कथयिष्यति अग्रे। नाम वस्तुतः अन्नन्तस्य उदाहरणम् अस्माभिः दृष्टं वर्तते, क्षन्तव्यः। इन्नन्तस्य सार्थकत्वेन अनर्थकत्वेन वा उदाहरणम् अस्माभिः दृष्टं वर्तते। अन्येपि अत्र ये वर्तन्ते, किम्? इन् अस्मन्, क्षन्तव्यः, अन् अस्मन्, एतेषाम् उदाहरणानि यद्यपि अत्र न प्रदत्तानि वर्तन्ते, परन्तु अचिरेण अग्रे ज्ञास्यन्ते, श्रोष्यन्ते। कथयति? इति वचनात्, मूले इति वचनात्। व्याख्याता कथयति एतच्च येन विधिः इति सूत्रे भाष्ये स्थितं। नाम येन विधिस्तदन्तस्य इति सूत्रे भाष्ये कृता अयं नियमः तत्र उक्तः वर्तते, परिभाषात्वेन स्वीक्रियते। परितः भाषते नियमान्, अनियमे नियमकारिणी च या भवति सा परिभाषा। समीचीनम्। कथयति अग्रे। अन्नन्तस्य उदाहरणं प्रस्तौति, यद्यपि मूले नास्ति, सद्यः नास्ति, परन्तु तथापि ददाति।
सद्यः मूले नास्ति, परन्तु इतस्ततः नाम राजन् शब्दः पूर्वं पठितः, अन्यः शब्दः अत्र यः स्वीक्रियमाणः वर्तते सः कदाचित् अग्रे पठ्येत। कदा इति राज्ञः इत्यत्र अर्थः अन् अर्थवान् एवं खलु। दाम्नः इत्यत्र तु अन् अनर्थकः वा न वा। तथापि अल्लोपोनः इत्यनेन अकारस्य लोपः भवति इति भावः एवं खलु। नाम सः विधिः तत्र प्रवर्तते एव इति भावः, क्रमशः कथयन्नस्ति। राज्ञः इत्यत्र अन् अर्थवान् नाम राजन् इति शब्दः वर्तते खलु। तत्र कनिन् इति प्रत्ययः भवति, राजधातुः कनिन्, तस्य अन् अवशिष्यते एवं खलु। दामन् इत्यत्र तु यः अन् अस्ति सः निरर्थकः। कुतः? यतोहि सः अन् इति नास्ति वस्तुतः तत्र प्रत्ययभागः, परन्तु कः वर्तते? औणादिकः मनिन् अस्ति तत्र, अथवा अष्टाध्यायीस्थः अपि भवितुमर्हति, अग्रे ज्ञास्यते, परन्तु प्रत्ययभेदः अस्ति। मनिन् दामन् इति शब्दः मन् प्रत्ययान्तः वर्तते, राजन् इति शब्दः अन् प्रत्ययान्तः वर्तते। तथापि उभयत्र अल्लोपोनः इति प्रवर्तते खलु। तेन किमुच्यते? तद् भस्य अनः अस्य लोपः भवति एवं खलु। तर्हि अल्लोपोनः इत्यत्र अन् इति यदि अर्थवानेव गृह्येत तर्हि प्रकृते दाम्नः इत्यत्र दामन् शब्दस्य षष्ठ्यादिषु अथवा द्वितीया बहुवचने दाम्नः इत्यत्र द्वितीया बहुवचनं तु स्यात् वा न वा इति द्रष्टव्यं, षष्ठी बहुवचनं तु भवत्येव। अतः कस्मिन् लिङ्गे अयं शब्दः इति अनुपदमेव स्फुटीभविष्यति अग्रे। दाम दामनि दामानि कदाचित् एवमपि स्यात्, अस्तु द्रक्ष्यामः। परन्तु षष्ठीविभक्तेः एकवचने तु उभयत्र समानं। तर्हि अत्र तु अन् नास्ति खलु, अत्र तु मन् अस्ति खलु इति चेत् अनिनस्मन् ग्रहणान्यर्थवताचानर्थकेन तन्तविधिं प्रयोजयन्ति इति न्यायेन प्रकृते अन् नाम दामन् इत्यत्र मन् इत्यस्य एकदेशः यः अन् सः निरर्थकोऽपि गृह्यते, अतः अल्लोपोनः इत्यादीनि कार्याणि सम्भवन्ति इति भावः। अस्याः पङ्क्तेः कथनस्य व्याख्यातुः अन्नन्तस्य उदाहरणं दृष्टं। परिभाषायाम् अग्रिमः कः विषयः? इन् अनिनस्मिन् अनिनस्मन् अन् इन् इन् इन्नन्तस्य तु अस्माभिः चर्चा मूले एव कृता। तथापि यथाक्रमं वदन्नस्ति व्याख्याता कथयति पश्यन्तु। शारङ्गी इत्यत्र इन् अर्थवान्, यशस्वी इत्यत्र तु अनर्थकः एवं खलु। अस्मिन् विषये अस्माभिः उक्तमेव विस्तरेण, अतः अत्र भवताम् अवगमनं स्यादेव इति विश्वसिमि। अग्रे कथयति सुपयाः इत्यत्र तत्र शाकल्यनियमेन विसर्गः न श्रूयमाणः वर्तते। सुपयाः इत्यत्र अस् अर्थवान् असन्तस्य उदाहरणं कथयति। सुस्रोताः इत्यत्र तु अनर्थकः। सुपयाः इत्यत्र असुन् प्रत्ययः भवति, तस्य अस् अवशिष्यते। सुस्रोतसा इत्यत्र तु तत्र तुट् सहितः असुन् भवति। अस् एव, परन्तु तुट् सहितः असुन् भवति, अतः उभयोः भेदः वर्तते एवं खलु। नाम प्रत्ययभेदः उभयत्र वर्तते। तर्हि सुस्रोतस् इत्यत्र तुट्सहितः तस् यः वर्तते सः न अस् यः वर्तते सुपयस् इत्यत्र सः एव अस् अत्र गृह्येत।
क्व कदा अत्वसन्तस्य च धातोः इत्यनेन दीर्घे कर्तव्ये। तर्हि यदि सार्थकस्य एव ग्रहणं स्यात् तर्हि सुपयाः इत्यत्र एव दीर्घः भवेत्। सुश्रोताः इत्यत्र दीर्घः न भवेत्। सुपयस् इति मूलतः शब्दः भवति, सुश्रोतस् इति च मूलतः शब्दः भवति, परन्तु सुपयस् इत्यत्र यः अस् सः अर्थवान्, सुश्रोतस् इत्यत्र यः तस् इत्यस्य अस् सः अनर्थकः। तथापि अनिनस्मन् ग्रहणान्यर्थवता च अनर्थकेन दन्तविधिं प्रयोजयन्ति इति अयम् असन्तत्वात् यः दीर्घः वर्तते सः दीर्घः सार्थकेऽपि प्रवर्तते निरर्थकेऽपि प्रवर्तते इति भावः। एवं खलु मन् अवशिष्टः तद्विषये अपि कथयन् अस्ति। कथयति सुशर्म इत्यत्र मन् अर्थवान्, मनिन् प्रत्ययः भवति तत्र। सुप्रतिमा इत्यत्र तु अनर्थकः, तत्र इमनिच् प्रत्ययः भवति। इमनिचः इमन् अवशिष्यते, एवं किल। अतः मनः इति न ङीप्। नाम यदि मनः इत्यत्र सार्थकः मन् एव स्वीकृतः सुशर्मन् इत्यत्र, तर्हि तत्रैव ङीपः निषेधः भविष्यति स्त्रियां। सुप्रथिमन् इत्यत्र यः मन् अनर्थकः वर्तते इम्निच् प्रत्ययस्य एकदेशविशेषः तत्र न भविष्यति। अतः एव अनिनस्मन् ग्रहणान्यर्थवता च अनर्थकेन च दन्तविधिं प्रयोजयन्ति इति न्यायं पुरस्कृत्य प्रकृते ङीप् उभयत्रापि प्रवर्तते, सार्थकत्वपक्षे निरर्थकत्वपक्षे अपि। सम्यक् इति परिभाषासम्बद्धानि सर्वाण्यपि उदाहरणानि प्रकृते प्रदत्तानि। अधुना अग्रे कथयति अर्यमन् शब्दे पूषन् शब्दे च अल्लोपे विशेषः इत्याह अर्यमणि इति। सप्तमीविभक्तेः एकवचने। एवं खलु अर्यमन् शब्दे पूषन् शब्दे च, एवं किल। अन्यानि रूपाणि तर्हि कथमत्र इति चेत् तत्र अर्यमा प्रथमाविभक्तेः एकवचने अर्यमा इति रूपम्। अर्यमा अर्यमणौ अर्यमणः। हे अर्यमन् हे अर्यमणौ हे अर्यमणः। द्वितीया अर्यमणम् अर्यमणौ अर्यम्णः इति द्वितीया बहुवचने अर्यम्णः इति रूपम्। तृतीया अर्यम्णा अर्यमभ्याम्। अर्यमन् इति शब्दः खलु, अर्यमभ्याम् अर्यमभिः। चतुर्थी अर्यम्णे अर्यमभ्याम् अर्यमभ्यः। पञ्चमी अर्यम्णः अर्यमभ्याम् अर्यमभ्यः। षष्ठी अर्यम्णः अर्यम्णोः अर्यम्णां। सप्तम्याम् अस्ति विशेषः। अर्यम्णि अर्यमणि इति रूपद्वयमस्ति मूले प्रदर्शितं। पश्यन्तु कथयति विभाषाङीष्योः इत्यल्लोपविकल्पः। अपि च तत्र सौ परतः नाम प्रथमाविभक्तेः एकवचने सौ परतः दीर्घस्तु तदेव सौ च। तत्र इन्हन् पूषार्यमणां शौ इत्यतः इन्हन् पूषार्यमणाम् इत्यस्य अनुवृत्त्या। कथयति विभाषाङीष्योः इति अल्लोपः। शसादावचितो नित्यम् अल्लोपः उक्तप्रायः इति भावः। शसादौ अचिपरतः तु नित्यतया अल्लोपः अल्लोपो नः इत्यनेन भविष्यति इति तु उक्तमेव अस्ति इति। साक्षात् एवमेव रूपं पूषन् इति शब्दस्यापि। पूषा पूषणौ पूषणः, हे पूषन् हे पूषणौ हे पूषणः। ततः तत्र द्वितीयायां पूषणं पूषणौ पूषणः, एवं किल। चतुर्थ्यां पूषणे
पूष तृतीयायां पूषणा पूषभ्यां पूषभिः चतुर्थी पूषणे पूषभ्यां पूषभ्यः पञ्चमी पूषणः पूषभ्यां पूषभ्यः षष्ठी पूषणः पूषणः पूषणोः पूषणां सप्तमी पूषणी पूषणि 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 विभाषाङ्गेष्योः पूषणोः पूषणाम् इत्येवं रीत्या अस्यापि शब्दस्य रूपम् अत्र सेत्स्यति। अग्रिमपाठे वयम् अग्रिमं शब्दमादाय विमर्शं करिष्यामः। अद्यतनपाठः अत्रैव उपसंह्रियते। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च हलन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे एषः 22 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।